कुले आर्द्रां पुष्करिणीं पुष्टिं सुवर्णां हेममालिनीं हिरण्मयीं लक्ष्मीं जातवेदो ममावह आर्द्रां यःकरिणीं यष्टिं पिङ्गलां पद्ममालिनीं विन्देयं पुरुषानः श्रुतिः प्रयतो भूत्वा जुहुयादाज्यमन्वः श्रियः पञ्चदशर्चं च श्रीकामः सततं जपेत् कर्दमश्चैव चिक्लीत इति विश्रुताः हृदयस्ते त्रयः पुत्रा स्वयं श्रीदेवी देवता पद्म ऊरो पद्माक्षी पद्मसम्भवे भजस्व पद्माक्षी येन सौख्यं लभाम्यहम् अश्वदायि च गोदायि धनदायि महाधने धनं मे जुषतां देवीं सर्वकामार्थसिद्धये पौत्र्याग्नि सर्वाभां श्रीमहालक्ष्मीमुपास्महे निर्धनं वायुर्धनं सूर्योधनं वसुः धनमिन्द्रो बृहस्पतिर्वरुणं धनमश्नुते सोमं विवदु वृत्रः सोमन्धनस्य सोमिनो मह्यं ददातु सोमिनी न लोभो नाशुभामतिः भवन्ति कृतपुण्यानां भक्तानां श्रीसूक्तं जपेत् सदा देवि भावरिदिवो अभ्रस्य विद्युतः